एव वयं सर्वेपि तत्र चलामः जीवयात्रां सफलं करिष्यामः। एतेपि रिजिस्ट्रार् महोदयः उक्तवन्तः सूर्यस्य फलमपि पितृचिन्ता रवेः फलं मनोबुद्धि प्रसादञ्च मातृचिन्ता च चन्द्रमाः भ्राता भुज्यगणेनैव कुजेनैव विचिन्तयेत् प्रज्ञानं च कर्मविज्ञानं बुधेनैव विचिन्तयेत् मनोबुद्धि प्रसादञ्च गुरुणा देहपुष्टिश्च बुद्धि पुत्रार्थ संपदः शुक्रहानेव सुखस्थानं शनिः आयुष्यं जीवनोपायं शनेश्च तत्र प्रभावः भवति। वयं भवन्तः सर्वेपि इतः परं वीसी महोदयैः किञ्चित् चर्चां कृत्वा अन्तरिक्षविज्ञानमपि पाठ्यांशरूपेण स्थाप्यते चेत् वयं धन्याः भवामः। तत्र अन्तरिक्षस्थानं गत्वा वयं कृषिविज्ञानं तदनन्तरं भूविज्ञानं जलविज्ञानं यत् यत् विज्ञानं यानि विज्ञानानि सन्ति तानि सर्वाणि विज्ञानान्यपि तेनैव साधयामः इत्यत्र नास्ति संशीतिरेशः। अन्तरिक्षविज्ञानस्य पाठ्यांशरूपेण भवतु इति अस्य अहम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः प्रणामान् समर्पयामि।